प्रक्षालयति। किं कारणम्? एकदा प्रक्षाल्य स्थापितम्, आवर्षं तथैव स्थापयामः चेत् किं भविष्यति? केवलं जलं पूरयति, अन्ये स्थापयति। अस्माकं भाषा शुद्धा न भवति। अस्माकम् उपरि केचन आक्षेपाः सन्ति यत् भवन्तः मम नाम भवतः नाम इत्येव वदन्ति। अग्रे भवन्तः द्विवचनं त्यक्तवन्तः, पंचमी विभक्तिमपि त्यक्तवन्तः, वयं किमपि न त्यक्तवन्तः। किन्तु यदि वयं सम्यक् भाषां न वदामः, शुद्धां भाषां न वदामः, तर्हि किं भवति? न शुद्धा भवेत्। एतदर्थं भाषाप्रशिक्षणं, भाषाशिक्षणम् अस्ति अस्माकं, किन्तु तत्र निरन्तरताम् आनेतुं, शुद्धताम् आनेतुं प्रशिक्षणम् आवश्यकम्। प्रशिक्षणवर्गेषु एतादृश प्रशिक्षणं शिबिरस्य यत् भवति खलु 10 दिनानि तत् न, किन्तु भाषादृष्ट्या प्रशिक्षणं, भाषापरिष्कारः यत्र भवति तादृशं प्रशिक्षणं कोऽपि गतवान् अस्ति वा? अस्माकं भाषायां ये दोषाः सन्ति तेषां निवारणार्थं प्रशिक्षणम् अत्यावश्यकम्। वयं शिबिरमाध्यमेन पठितवन्तः, प्रबोधनवर्गं पठितवन्तः, किन्तु तत्र यद् वयं पठामः तत् कथमस्ति? आचार्यः पादमादत्ते यः गुरुः भवति तस्मात् वयं 1/4 इति वदामः, 1/4 एव स्वीकुर्मः। अनन्तरं पादं शिष्यः स्वमेधया, मेधा नाम बुद्धिः, स्वस्य बुद्ध्या सः इतोपि 1/4 प्राप्नोति, नाम अर्धज्ञानं तत्र तस्य भवति। पादं स्वब्रह्मचारिभ्यः, तत्र स्वमित्राणि, स्वपरिवेशे विद्यमानाः ये जनाः, इतः प्रशिक्षणस्य आरम्भः भवति। प्रशिक्षणे कथं भवति? यस्मिन् परिसरे, यस्मिन् परिवारे वयं निवसामः तां भाषां श्रुत्वा एव अस्माकं भाषापरिष्कारः भवति। यस्मिन् परिसरे यदि भवन्तः नैयायिकानां परिसरे निवसन्ति, भवतां भाषायां न्यायविहितशब्दाः आगच्छन्ति। भवन्तः यदि वैयाकरणे सह निवसन्ति तर्हि ते शब्दाः भाषायाम् आगच्छन्ति। अस्माकं ये अन्ये कार्यकर्तारः सन्ति तैः सह यथा यथा संस्कृतेन व्यवहरामः तथा तथा अस्माकं भाषा अपि शुद्धा भवति। अस्माकम् एकः ज्येष्ठः कार्यकर्ता अस्ति, सः यदा भाषणं करोति तर्हि तदा तस्य मित्राणि भवन्ति, तान् वदति मम भाषणे ये दोषाः भवन्ति तान् किञ्चित् विलिख्य भाषणानन्तरं मां वदतु कुत्र दोषः अभवत्। आरम्भे तस्य भाषणे शुद्धशब्दाः एव चयनीयाः, किन्तु एवं सः भाषायां परिष्कारं कृतवान्। संस्कृतम् अजानन् जनः 10 वर्षेभ्यः एतावती प्रगतिं साधितवान् अस्ति। यदि यः सम्पूर्णं संस्कृतं न जानाति तादृशः जनः 10 वर्षे एतादृशीं प्रगतिं साधयति, तर्हि संस्कृतक्षेत्रे प्रतिदिनं पाठयन्तः पठन्तः वयं तादृशीं प्रगतिं किमर्थं साधयितुं न शक्नुमः? अहं प्रशिक्षणस्य इतोपि कश्चन बिन्दुं वदामि। प्रशिक्षणं नाम एकस्मिन् स्थाने एव
प्रशिक्षणम् अहं स्वयं करोमि। शक्यते वा? प्रदत्तं शिक्षणं नाम प्रशिक्षणम्, अग्रिमं शिक्षणं। शक्यते मम प्रशिक्षणम् अहं स्वयं करोमि। भगिन्यः चायं कुर्वन्ति, भवतीनां जन्मनि प्रथमवारं कृतं चायं, तथा च इदानीं यत् क्रियते तत् चायं, भेदः अस्ति वा? किमर्थं भेदः अस्ति? अभ्यासः। गीतायां चञ्चलं हि मनः कृष्णम् इति कृष्णः अर्जुनः कृष्णं वदति, तदा कृष्णः वदति अभ्यासेन वयं तत् साधयितुं शक्नुमः। चञ्चलं मनः अपि अभ्यासेन गच्छति आगच्छति। कति क्रियापदानि सन्ति? प्रत्येकं क्रियापदस्य अन्यत् क्रियापदान्तरम् अस्ति। इदानीं भ्रू इति अस्ति, भाषया एतत् करणीयं। शिक्षणस्य सः एकः भागः अस्ति। सः न वर्तते मम। द्वितीयं मम यत् जीवनस्य लक्ष्यमस्ति, उद्देश्यमस्ति, तत् पुनः पुनः स्मारयतु शिक्षणं। सैनिकाः भवन्तः अस्ति, दशमवर्षीयः छात्रः नववर्षीयं छात्रं पाठयति, नवमवर्षीयः छात्रः अष्टमवर्षीयं छात्रं पाठयति। एवं क्रमेण कुलपतिः यः अस्ति सः केवलं कान् पाठयति? दशमवर्षीयाः ये छात्राः सन्ति तान् पाठयति स्म। नाम पूर्वं या पद्धतिः आसीत् तत्र शिक्षणं भवति स्म, तेन सह प्रशिक्षणं कथम्? इदानीं गोवायां तस्य गुरुकुलमस्ति, तस्य गुरुकुले एकः व्याकरण अध्यापकः आसीत्। 32 वयस्कः, कोरोना कालसमये तरुणः, तस्य प्रायः तेन 5 अथवा 6 छात्राः उत्तमतया पाठिताः। नाम अस्माकं कथनानुसारं बैच् द्वयं, प्रथमपर्यायः द्वितीयपर्यायः, वैष्णवपर्यायः। प्रथमपर्यायस्य छात्राः 2 छात्राः, अनन्तरं द्वितीयपर्यायस्य मित्राः छात्राः। कोरोना काले मे मासे सः अकस्मात् जीवनं, किन्तु तत्र तथा व्यवस्था अस्ति, उन्नतस्तरे पठन्तः छात्राः निम्नस्तरे पठतां छात्राणाम् अध्ययनम् आरभ्यते। नाम प्रशिक्षणं यदि भवति उन्नतस्तरे ये भवन्ति ते निम्नस्तरे पाठयितुं शक्नुमः। प्रशिक्षणम् एतदर्थम् आवश्यकं भवति। तत्र पाठशालायाः कार्यं किमपि स्थगितं न भवति। द्वितीयक्षणे तत्र व्यवस्था आरब्धा, भारः आगतः, किन्तु प्रशिक्षणे एतत् साधनं भवति। गेप् इति यद् वदामः वयं, यदि वयं सर्वे प्रशिक्षणं प्राप्नुमः सम्यक्, तर्हि अन्तरं यद् भवति तत् नष्टं भवति। एकः नास्ति चेत् तस्य स्थाने द्वितीयः झटिति आगच्छति। मम तद्विषयकं प्रशिक्षणं नास्ति। आदर्शशिबिरं भवति, आदर्शशिबिरस्य अपि प्रशिक्षणम् आवश्यकं भवति। एकः शिक्षकः नास्ति नाम सम्पूर्णगुर्जरप्रान्ते एकः अपि शिक्षकः नास्ति। द्वितीयप्रान्तात् आनेतव्यः एवं न। जनाः प्रतिदिनं विद्यालये यत् पाठयन्ति तत् न, किन्तु अहं प्रतिदिनं संस्कृतं पाठयामि। कति जनाः सन्ति विद्यालये भवति तत् विहाय महोदय पाठयन्ति, तदा यदा भवान् पाठितवान् तर्हि मया एतत् पूर्वं न ज्ञातम्, इदानीं ज्ञातं। नाम स्वप्रशिक्षणं, नाम वयं मिलित्वा यत् कुर्मः सः एकः भागः, किन्तु मम प्रशिक्षणे एतदपि अन्तर्गतं शक्यते। एषा निरन्तरं नाम
प्रशिक्षणस्य शिक्षणं कदाचित् स्थगितं भवति किन्तु शिक्षणमपि स्थगितं न भवति नूतनान् विषयान् वयं पठामः एवं प्रकारेण वयं यदि स्वकीयं प्रशिक्षणं कुर्वन्तः भवामः तर्हि तस्य परिणामः अस्माकं भाषा शुद्धा भवति ममापि इदानीमपि विश्वासः नास्ति आत्मविश्वासः नास्ति अहम् एकघण्टा यावत् संस्कृतं वदामि किन्तु मम एकः अपि दोषः न भवेत् न भविष्यति इति वक्तुम् अहमपि न शक्नोमि दोषाः भवन्ति किन्तु तत्र अहं दोषाणां परिमार्जनं दूरीकरणं कर्तुं शक्नोमि वा अतः यावत् शक्यं वयम् अधिकतया स्वभाषापरिष्कारविषये तदा सः सम्भाषणसन्देशे आगतं वा आगतां कथां लेखं मां पृच्छति महोदय गतसमये सः तत् एका काचित् केरले भगिनी तत् चीटिकाविषये कथां सम्भाषणसन्देशे अग्रलेखे एव कथा आसीत् सा तां लाटरी टिकेट् सा तत् प्रत्यर्पयति एवं कापि सन्दर्भः आसीत् तस्य सः तां कथां मां श्रावितवान् मम झटिति स्मरणं सा सामान्यतः भाद्रपदमासे आगता कथा आसीत् नाम लेखः सः महोदय आरम्भे सः तत् पठितवान् वा भवान् मम झटिति अवगमनं न अभवत् अनन्तरम् अभवत् किन्तु सः झटिति मां पठति भवान् सम्भाषणसन्देशं न पठितवान् वा अनन्तरं मम स्मरणम् अभवत् चर्चा अभवत् किन्तु एवं जनाः सन्ति सः अग्रे गत्वा किं करोति तत्र विद्यमानम् एतादृशम् अंशं स्वीकृत्य मराठीभाषायां तस्य लेखनं कारयित्वा तत् वर्तमानपत्रेषु प्रसारयति सम्भाषणसन्देशमपि वयं पूर्णतया सम्पूर्णं सम्भाषणसन्देशं पठामः अस्माकं भाषा आरम्भं अस्य मासस्य इदानीं जानेवारि मासस्य आगमिष्यति पूर्णं सन्देशं वयं पठामः प्रतिदिनम् एकं पठनम् इति चिन्तयति एड्वर्टैस्मेण्ट् पठनीयदृष्ट्या वैयाकरणाः आक्षेपं कुर्वन्ति सम्पादकपत्रं लिखन्ति महोदय एतत् व्याकरणदृष्ट्या कथं पदं सिद्धं तद् वदन्तु अतः वयं सम्भाषणसन्देशं पठामः अहं कांश्चन उपायान् उक्तवान् एकदा तेषाम् उपायानां चिन्तनं कृत्वा सत्रं समापयामः मम प्रशिक्षणं कथं भवितुम् अर्हति एकम् अहं प्रतिदिनं संस्कृतमेव वदामि शक्यते ज्ञानार्थं भाषावाकः शुद्धिकौमुदी इत्यादि पुस्तकानां पठनं शक्यते तृतीयं नित्यपाठः वयं यदि नित्यं पाठयामः एकं ग्रन्थं वयं यदि पाठयामः अहं पठनसमये अहम् इदानीं मम अनुभवं वदामि संवायिते इति एकं रूपं भवति तदा अहं किं छात्राः पूर्वतः सन्ति संवायिते इति अहं तदा उक्तवान् प्रयोजकस्य नाम निजन्दानन्तरं तत्र कर्मणि अभवत् इत्यादि उक्तवान् किन्तु मम एतावन्ति वर्षाणि निजन्तस्य अनन्तरं कर्मणि भवति कर्मणि प्रत्ययः भवति इति ज्ञानं नासीत् अनन्तरं वैयाकरणम् उक्तवान् सः उक्तवान् बहूनि रूपाणि एवं सन्ति यानि निजन्तकर्मणि तथा च सामान्यकर्मणि मध्ये भेदः नास्ति कुत्रचित् भेदः अस्ति तेन अस्माकम् अवगमनमेव न भवति नाम एकस्य भागस्य एव मम कृते ज्ञानं नासीत् मम ज्ञानोदयः अहम् एतत् न पठितवान् एवं परिष्कारः
नाम स्वस्मिन् परिष्कारः भवति। यदा वयं पाठयामः, विद्यालयस्य पाठनं कथं भवति, तावदेव किञ्चन पुस्तकं भवति, तस्य कार्यरतः अस्मि, मया संस्कृताय किमपि करणीयम्, संस्कृतात् अहं बहुविधं ज्ञानं प्राप्नुवन् अस्मि। अनन्तरं संस्कृतस्य कृते जीवन्, अहं संस्कृतस्य भक्तः अस्मि, तथैव संस्कृते एव सर्वम् अस्ति। अस्तु, अत्र मां विषयम् उपस्थापयितुं समयं ये कल्पितवन्तः तेभ्यः मम पक्षतः धन्यवादः। कदाचित् तदवधानेन वा अज्ञानेन वा भाषणे दोषाः भवेयुः, किन्तु यदि अस्माकं प्रशिक्षणं भाषादृष्ट्या प्रशिक्षणं न भवति तर्हि वयम् अन्यान् दातुं न शक्नुमः। यस्य सविधे 100 रूप्यकाणि सन्ति सः एव किमपि दातुं शक्नोति। यस्य समीपे 5 रूप्यकाणि सन्ति सः अधिकं चेत् 5 रूप्यकाणि दातुं शक्नोति। यस्य सविधे 10 क्रियापदानि सन्ति सः कथञ्चित् 5 क्रियापदानि वक्तुं शक्नोति। यस्य सविधे 100 क्रियापदानां ज्ञानमस्ति सः कथञ्चित् 50 सुभाषितानि वक्तुं शक्नोति। अतः अस्माकं कृते प्रशिक्षणम् आवश्यकम्। प्रशिक्षणं केन माध्यमेन वयं कर्तुं शक्नुमः। अहं शिक्षितः यद्यपि अस्मि, किन्तु शिक्षितस्य कृते प्रशिक्षणम् आवश्यकम् इति उक्त्वा विरमामि। धन्यवादः। भाषाशिक्षणं प्राप्त एतत् विषये महोदयः चर्चाद्वारा सम्यक् प्रतिपादितवान्। महोदयस्य बहुशः धन्यवादाः। तत्परम् अहम् अस्य सत्रस्य अध्यक्षमहोदयं संस्कृतभारत्याः नासिसचिवं श्री जयशङ्करमहोदयम् अध्यक्षप्रवचनाय निवेदयामि। आगच्छतु। अत्र आगतवन्तः सर्वेपि कार्यकर्तारः भगिन्यः भ्रातरश्च। सत्राध्यक्षत्वेन मया येन सत्रं स्वीकृतं तस्य साररूपेण मया वक्तव्यं भवति। एकः अस्माकं क्रमः अस्ति। अस्माकं मनसि क्रमः भवेत्। भाषा पाठनाय कः क्रमः? तर्हि समाजं गत्वा वयं 10 दिनानां घण्टाद्वयस्य शिबिरं चालयामः। अतः प्रथमक्रमः अस्ति अस्माकं सम्भाषणशिबिरम्। सम्भाषणशिबिरम् एव मुख्यम्। अस्माकम् अधिष्ठानं वयं चिन्तयामः तर्हि सम्भाषणशिबिरम् एव अस्ति। अतः अधिकाधिकं सम्भाषणशिबिरं वयं समाजं नयामः, समाजं गत्वा स्वीकुर्मः, तर्हि समाजं संस्कृतं नेतुं वयं शक्नुमः। अनन्तरं शिबिरम् आगत्य ये पठन्ति ते कदाचित् संस्कृतप्रीतिकारणात् संस्कृतशिक्षकः अस्ति अत्र आगच्छति भवतु न, परन्तु अनन्तरं तस्य संस्कृतप्रीतिः कथम् अस्माभिः वर्धनीया। अतः साप्ताहिकमेलनं तत्र अस्माकम् अवधानं भवेत्। साप्ताहिकमेलने वयं भाषां पाठयामः। अनन्तरं कार्यक्रमः भवति चेत् कदाचित् कार्यक्रमस्य चिन्तनं कुर्मः। एवं साप्ताहिकमेलनं जनाः आगच्छन्ति तर्हि शनैः शनैः संस्कृतशिक्षकः भवतु नाम
अस्ति संस्कृतसाधनेन एव वयम् अग्रे गच्छामः। ध्येयं प्रति गमनाय अस्माकं साधनं तु संस्कृतमेव अस्ति। अतः भाषाशुद्धिविषये महोदयेन बहु सम्यक् इदानीम् उक्तम् अस्ति। अतः सम्भाषणशिबिरम् अनन्तरं साप्ताहिकमेलनं पुनश्च यदा अवकाशदिनानि आगच्छन्ति तदा दिनत्रयस्य 5 दिनानां 12 दिनानां वयं भाषाबोधनवर्गं कुर्मः। तादृशाः पुनः तत्र आगच्छेयुः। तत्र भाषामेव वयं पाठयामः, परन्तु केवलं भाषा न भवति। वयं जानीमः भाषया सह कार्यकर्ता, तत्र कार्यकर्तॄणामपि निर्मितिः तत्र अस्माकम् आवासीयवर्गे अपि भवति। पुनः भाषा आगता, किञ्चित् इदानीं सम्भाषणम् आगतं, तर्हि मयापि कार्यकर्तारूपेण संस्कृतसेवा करणीया, संस्कृतकार्यं करणीयम्। अतः अहं प्रशिक्षणं प्राप्स्यामि। अतः भाषा कथं पाठनीया तत्र पुनः शिक्षणं भवति। एका कला अस्ति, एका विधिः अस्ति, कथं सम्भाषणं पाठनीयम्। इदानीं स्वामीजी अस्माकं पुरतः अस्ति, तत् स्मरणे मम आगतं। स्वामी अक्षयानन्दजी भवतु इदानीं तु बहुविधं तत्र गीताज्ञानं भवतु वा अन्यत् पाठनं भवतु, तत् सर्वं स्वामीजी करोति। परन्तु मया दृष्टम्, अहं मेलनाय गतवान्, तदा महोदयस्य उत्पीठिकायां भाषाप्रवेशस्य पुस्तकमासीत्। मया पृष्टं, महोदय भाषाप्रवेशस्य भवान् किम्? इदानीमपि अहं यत् मम मुख्यं कार्यम् अस्ति एव तदपि इदानीमपि करोमि। इदानीमपि भाषां पाठयामि। स्वामीजी आन्लैन् माध्यमेन अन्यथा अवसरः मिलति चेत् साक्षात् अपि भाषाम् अपि पाठयामि। किमर्थम् एतत् सर्वं? भाषा पाठनमपि एका कला अस्ति, एका विधिः अस्ति। अतः तेन एव भाषायाः शुद्धिः भवति। पुनः अस्माकम् एकः अजागृतमनः भवति। वयं सम्भाषणं प्रति अवधानं कुर्मः, शुद्धिविषये अवधानं कुर्मः, अनन्तरं पुनः पाठयामः शिबिरं गत्वा वयम्। अनन्तरं यदा कदा अवसरः मिलति चेत् भाषायाः विषये वा किमपि वयं भाषणं कुर्मः किमपि, तदा बहुवारं दोषाः जाताः, तत्कालं ध्याने न भवति, परन्तु मनसि तत्र एकः प्रभावः एव तत्र भवति। अनन्तरं किञ्चित् शान्त्या उपविशामः, पुनः चिन्तनं कुर्मः, तर्हि स्वयमेव आगच्छति, अत्र मम दोषाः जाताः, अत्र मया एवं वक्तव्यं नास्ति, अहम् एवम् उक्तवान्। स्वयमेव पाठनं भवति, स्वयमेव शिक्षणं भवति। अतः सम्भाषणविषये वयम् एव भाषा दृढीकरणं भवति, भाषायाः शुद्धिः अपि शनैः शनैः आगच्छति। अतः एषः अस्माकं भाषापठनस्य क्रमः अस्ति। तेन सह कानिचन पुस्तकानि अपि अस्माभिः पठनीयानि भवन्ति। अभ्यासदर्शिनी, तथैव कालबोधिनी, प्रारम्भिकस्तरे विभक्तिवर्धनी, एवमेव अग्रे गच्छामः। तर्हि अनन्तरं शुद्धिकौमुदी, भाषापाठः, बहूनि पुस्तकानि इदानीं भाषावृद्धिकरणाय, भाषाशुद्धीकरणाय सन्ति। अतः स्वाध्यायानि मित्राणि न पठितव्यं, तत्र अस्माकं सर्वेषाम् अवधानं भवेत्। वयं संस्कृतकार्यकर्तारः स्मः, अतः संस्कृतं कदापि न त्यजामः। परस्परं
परमपि अस्मासुपि अत्र महोदयेन यथा उक्तं तथैव श्वः सायंपर्यन्तं निश्चयेन अत्र वातावरणं भवेत्। वातावरणम् अस्माभिः निर्मातव्यमस्ति। संस्कृतभारत्याः संस्कृतकार्यकर्तॄणां सम्मेलनमस्ति। अतः श्वः सायंपर्यन्तं तु व्रतपूर्वकं वयं संस्कृतेन वदामः। व्रतपूर्वकं वयं वदामः चेत् इतः एव पुनः मनसि बहिर्गत्वापि सहजतया संस्कृतमेव आगमिष्यति। अनन्तरं पुनः भाषाविस्मरणं भवति। बहुवारं वयं सम्मेलनं गच्छामः वा अखिलभारतीयकार्यक्रमः भवति तत्र गच्छामः आगच्छति। ममापि मनः नास्ति अत्र आगन्तुं। भवतामेव समयः नष्टः भवति मम आगमनेन इति अहं जानामि। किन्तु किमस्ति, अहं बहुवारं निवेदितवान्, अन्येपि कार्यकर्तारः उक्तवन्तः अस्माकं यानानि यथास्थानं स्थापयन्तु यथास्थानम्। इदानीं न स्थापितं तर्हि स्वयं नन्दकिशोरजी सर्वाणि कार्याणि त्यक्त्वा यानानां यानक्रमाङ्कसङ्ख्यां लिखित्वा दत्तवान् अस्ति। इदानीं यदि तथापि न शृण्वन्ति तर्हि यानस्वामिनः नामोच्चारणमपि करिष्यामि। तथा न भवति। TJ05 JA7064 Desire, TJ17 BN 9343 Wagoner, TJ06 JE8957 Nano। बहूनि यानानि सन्ति, प्रायः अत्र 15 यानानि हॉस्पिटल परिसरे स्थापितानि सन्ति। यदि सर्वेषां क्रमाङ्कान् अहं पठिष्यामि अस्माकमेव समयः नष्टः भविष्यति।
ऑक्सफोर्ड विश्वविद्यालयस्य एक एटिमोलॉजिकल डिक्शनरी अस्ति। इति प्रतिशब्दस्य विवरणं कुतः सः शब्दः आगतः तत्र पश्यतु। तत्र दृष्टं तत्र लिखितमस्ति एते इति शब्दः तमः इति तमस् इति शब्दः तमसः इति संस्कृतशब्दतः आगतः। तदा मम जिज्ञासा ततोपि दृष्टवान् बहवः शब्दाः सन्ति आङ्ग्लभाषायाम् अथवा लाटिन् भाषायामपि ये शब्दाः उपयुज्यन्ते तत्र बहवः शब्दाः तस्य मूलं एतेषां शब्दानां मूलं ते लिखितवन्तः न एकः भारतीयः लिखितवान् पाश्चात्याः तदपि ऑक्सफोर्ड विश्वविद्यालयः इति अत्यन्तं प्रतिष्ठितः विश्वविद्यालयः तेषां कोशे सर्वेपि प्राप्तुं शक्नुवन्ति ऑनलाइन कोशः अस्ति तत्र लिखितमस्ति। एवं विविधेषु देशेषु एवं प्रकारेण संस्कृतभाषायाः प्रभावः अस्ति उपयोगः अस्ति अध्ययनं प्रचलति। तत्र एतत् सामान्यतया बहु विस्तरेण तत् पठितुम् अस्ति। विश्व संस्कृतसम्मेलनमिति 3 वर्षेषु एकवारं प्रचलति। परन्तु तस्य नेतृत्वं पूर्णतया भारतेन न क्रियते। वस्तुतया विदेशीयाः एव तस्य नेतृत्वं वहन्ति स्म। समीपकाले भारतस्य राष्ट्रीयसंस्कृतसंस्थानस्य कुलपतिः एते सर्वे तत्र अग्रेसराः किञ्चित् कालानन्तरम् आगताः आसन्। तत्र ते किमर्थम् आरब्धवन्तः किमर्थं तत् प्रचलति इत्यादि एकः विषयः चिन्तनीयः। अन्ते तद्विषये किञ्चित् वयं चिन्तयामः। परन्तु एवं विश्वस्तरे संस्कृताय सम्मेलनम् अपि प्रचलति। विभिन्नदेशेषु प्रचलति। भारते थाईलैण्ड् मध्ये आसीत्, भिन्नभिन्नदेशेषु पेरिस् मध्ये आसीत्, बैंकॉक मध्ये आसीत्, एवं भिन्नभिन्नदेशेषु 3 वर्षेषु अन्तरङ्गे संस्कृतपठनाय उत्साहः दृश्यते। तत्र कारणद्वयम्। एकं तु वेदान्ते तेषां रुचिः। यदा स्वामी विवेकानन्दः विशेष्य तस्मिन् काले यदा विदेशं गत्वा तत्र वेदान्तप्रचारः जातः ततः तेषां रुचिः उत्पन्ना। तदपि एकं कारणमस्ति। बहवः भगवद्गीतां पठितुं वेदान्तं पठितुं संस्कृतपठनम् आरब्धवन्तः। पुनः इदानीं योगकारणेन अपि एकः उत्साहः अस्ति। तथैव भाषाशास्त्रं सम्यक् उच्चारणम् अमेरिकायाम् अस्ति स्पीच् थेरापि। तत्र केषाञ्चन रोगरीत्या तदेक व्यवसायरूपेणापि विदेशेषु तत्र प्रचलति। तथैव अद्य अन्यदेकम् आकर्षणं तत्र दृष्टं। नूतनानि नामानि कोऽपि एकः कम्पनी आरम्भं करोति ते चिन्तयन्ति संस्कृतनाम आवश्यकम् अन्वेषणं कुर्वन्ति। एकं नाम चित्वा ददाति चेत् तदर्थं ते सम्यक् धनं यच्छन्ति। तदपि एकः इण्डस्ट्री इव एक आयः तन्माध्यमेन केचन प्राप्नुवन्ति। तदपि चलति। एवं विश्वे सामान्यतया औपचारिकरीत्या संस्कृतस्य स्वीकरणं तस्य अध्ययनम् इत्यादिकं सामान्यतया प्रचलति। अपरः एकः अंशः अपि तत्र योजनीयः अस्ति। वयं वदामः संस्कृतं विश्वभाषा। कथं संस्कृतं विश्वभाषा भवति? तथा लोके विद्यमानभाषाणाम् अध्ययनं ये कृतवन्तः ते उक्तवन्तः तत्र भाषा एक माता एक कुटुम्बमस्ति तस्य विभाजनं कृत्वा इण्डो यूरोपियन् लैङ्ग्वेजेस् जर्मानिक् लैङ्ग्वेजेस् इत्यादि विभाजनं कृतवन्तः। तदा तस्य मूलरूपेण एका भाषा मातृपदे आसीत् इति वदन्ति। का सा भाषा इति पृच्छति तर्हि तेषां स्पष्टम् उत्तरं नास्ति। बहवः वदन्ति सा मातृस्थानीया भाषा संस्कृतभाषा अस्ति। कारणं संस्कृतभाषा शब्दाः सामान्यतया अरेबियन् भाषासु दृश्यन्ते, यूरोपियन् भाषासु दृश्यन्ते। एवं लोके विद्यमान सर्वभाषाणां मध्ये संस्कृतशब्दाः उपलभ्यन्ते। एकं कारणं। तर्हि एकं मूलरूपेण एका भाषा आसीत्। एतेषां सम्बन्धिनी एका भाषा एव अस्ति। तद् संस्कृतमेव स्यात् इति बहु मतमस्ति। एतादृशविषयेषु इतोपि
अध्ययनम् इत्यादिकं करणीयम् एकः अंशः। द्वितीयं कदाचित् भासते तादृश अध्ययनं कृत्वा एषा भाषा एव प्राचीनतमा भाषा, लोके अत्यन्तं प्रथमा भाषा इति कथनेन कोऽपि लाभः अस्ति वा इत्यपि एकः विषयः अस्ति, अस्माभिः चिन्तनीयः। कदाचित् किमस्ति, तथा एक परस्पर किं वदामः, ऐक्यं न अनैक्यं भवति। भवान् प्रथमः, अहं प्रथमः। तर्हि केचन वदन्ति तपविभाषा प्राचीनतमा, संस्कृतं प्राचीनतमा, परस्परं किञ्चित् चर्चा चलति। तत्र तादृशविषयेषु चिन्तनीयं नास्ति, एकः सन्दर्भवशात् अंशः स्मरणीयः आसीत्। अपरं संस्कृतभारती 2000तमे वर्षे विदेशे कार्यारम्भं कृतवती। तत्र अमेरिकायां प्रथमतया सम्भाषणवर्गः जातः, कश्चित् पूर्णकालिकः तत्र गतः, अनन्तरं ततः केचन पूर्णकालिककार्यकर्तारः जाताः। एवं प्रकारेण अमेरिकायां संस्कृतभारत्याः योजनारूपेण कार्यारम्भः जातः। तथैव केचन भारतात् उद्योगार्थं विदेशेषु तत्र गतवन्तः, प्रशिक्षिताः कार्यकर्तारः सम्भाषणशिबिरं कर्तुम् आरब्धवन्तः। एवं प्रकारेण इङ्ग्लेण्ड् मध्येपि आरब्धम्, एवं कुत्रचित् तत्र आरम्भः जातः। संवादशाला दिल्ल्याम् इति प्रचलति स्म, तस्य प्रचारं श्रुत्वा केचन विदेशतः आगत्य तत्रापि पठितवन्तः। सामान्यतया 37 देशेभ्यः आगत्य संवादशालायां संस्कृतं पठित्वा गतवन्तः सन्ति विदेशीयाः। तदा संस्कृतभारती 2000तमे वर्षे अमेरिकायां कार्यारम्भं कृतवती। क्रमेण अन्येषु देशेषु अपि कार्यारम्भः जातः। प्रगतवर्षे दिल्ल्यां संस्कृतभारत्याः अधिवेशनं जातं, तत्र एकं चिन्तनम् अभवत्, येषु देशेषु संस्कृतभारत्याः कार्यं प्रचलति ततः प्रतिनिधयः आगच्छेयुः। तस्मिन् समये 21 देशेषु संस्कृतभारत्याः कार्यं प्रचलति स्म। तत्र सर्वत्र एवमेव सम्भाषणवर्गाः, प्रशिक्षणवर्गाः, बालकेन्द्रं, पत्राचारद्वारा संस्कृतपठनम्, एतावन्ति कार्याणि सामान्यतया सर्वेषु देशेषु प्रचलन्ति। इदानीं तदनन्तरं कोरोना सन्दर्भे अपि अन्तर्जालमाध्यमेन बहुत्र कार्याणि आरब्धानि। इदानीं 5 देशेषु कार्यवर्धनम् अभवत्। अधुना 26 देशेषु संस्कृतभारती नाम्ना कार्यं प्रचलति। तत्र बहुत्र एकः गणः अस्ति, 7 देशेषु न्यासाः सन्ति। तत्र एकः बालीविषये अहम् उक्तवान्, बालीमध्ये तत्र बालीभाषायाम् अस्ति द्वीपान्तरं संस्कृतम् इति तस्य नाम। द्वीपान्तरमिति बाली इत्यस्य प्राचीनतमं नाम इति ते उक्तवन्तः। द्वीपान्तरं संस्कृतं, बाली संस्कृतभारती इति वयं वदामः। तत्रत्यदेशस्य नाम तेन सह संस्कृतं योजयित्वा तेषां न्यासः अस्ति। बालीमध्ये अधुना 5 पूर्णकालिककार्यकर्तारः बालीतः एव विद्यमानाः सन्ति। अन्ये विदेशेषु 2 पूर्णकालिकौ अमेरिकायां गल्फ् मध्ये कार्यं कुरुताः। एवं सामान्यतया संस्कृतभारत्याः द्वारा कार्यं यदि चलति तत्र उल्लेखनीयः अंशः, उत्तरम् अंशः इति उक्त्वा विषयं समापयामि। एकम्, अत्र 26 देशेषु 19 देशेषु निरन्तरं सम्भाषणशिबिरं, वर्षे एकवारं वा प्रशिक्षणवर्गः, एवं रूपेण व्यवस्थितरूपेण कार्यं प्रचलति। अमेरिकायां 57 स्थानेषु गणाः सन्ति, तत्र कार्यं प्रचलति। प्रतिवर्षं प्रशिक्षणवर्गः, एवमेव सम्मेलनम् इत्यादि कार्याणि तत्र चलन्ति। इङ्ग्लेण्ड् मध्येपि तत्र प्रतिवर्षं प्रशिक्षणवर्गः, सम्भाषणवर्गः, पत्राचारस्य वर्गः इत्यादिकं प्रचलति। गल्फ् देशेषु तत्र उल्लेखनीयः एकः अंशः अस्ति। गल्फ् देशे एवमस्ति, यदि सरस्वत्याः चित्रं तत्र अस्ति। पाठ्यपुस्तके तत्र CBSE विद्यालयाः सन्ति,
पाठ्यपुस्तके यदि सरस्वत्याः चित्रमस्ति त्यजतु, स्वामी विवेकानन्दस्य चित्रमस्ति तर्हि तत्र यदा वितरणं करणीयं तस्य चित्रस्य उपरि ते कृष्णवर्णलेपनं कुर्वन्ति, अनन्तरमेव पुस्तकस्य वितरणं कुर्वन्ति। भूतकालः न वर्तमानकालः। मम साक्षात् अनुभवः अस्ति। कुत्र सेक्युलरिसम् इति वयं वदामः किल, किमर्थं ते कुर्वन्ति विषयः सः देशः अरेबियन् देशेषु तथा अस्ति। अतः इतः साक्षात् पुस्तकप्रेषणं न शक्यते, ततः कार्यकर्तारः आगच्छन्ति, ते नयन्ति, अन्यथा प्राप्तुं न शक्यते, ग्यारण्टी नास्ति। यदा गच्छति भवति किमपि नास्ति। पुनः आराधनायाः विषयः तु दूरे अस्ति। इदानीं किञ्चित् परिवर्तनमस्ति। स्वामिनारायणमन्दिरे अनुदानमध्ये निर्मीयमानमस्ति, एतादृश किञ्चित् परिवर्तनं जायमानमस्ति, परन्तु तत्र परिस्थितिः एषा आसीत्। यदा अहं प्रथमवारं गतवान् तदा रात्रि सर्वेषां कार्यं तथा अस्ति, प्रातः 7:30 षड्वादने गृहतः निर्गच्छन्ति, कार्यं समाप्य तथैव 6-7 एव गृहम् आगच्छन्ति। वॉइस चेक करो तो तत्र परिस्थितिः बहु विचित्रा अस्ति। तथापि तत्र सर्वत्र संस्कृतभारती कार्यम् इन्दोनेशिया विहाय अन्यत्र सर्वत्र भारतीयमूलानां मध्ये कार्यं प्रचलति। भारतः तत्र गत्वा स्थितवन्तः, तेषां प्रथम जनरेशन् वा द्वितीय तेषां गल्फ् मध्ये एवम् आसीत्। प्रथमं ते सामान्यतया 7-8 गृहम् आगच्छन्ति, अनन्तरं संस्कृतं पठितुम् आगन्तव्यं। तदा ते निश्चितवन्तः 10:00तः 12:00पर्यन्तं रात्रौ शिबिरं किञ्चित् दूरे अस्ति। एवं पब्लिक् स्थानानि न लभ्यन्ते, तत्र न शक्यते। कस्यचित् गृहे किञ्चित् विशालम् एकः प्रकोष्ठः अस्ति, तत्र वर्गस्य आयोजनमासीत्। किन्तु पादरक्षा एकत्र इदानीं द्वारे वयमत्र स्थापितवन्तः, तथा स्थापयामः चेत् आरक्षकाः गत्वा पृच्छन्ति, पश्यन्ति किमत्र चलति, कदाचित् जनान् गृह्णन्ति अपि। तत्रत्य स्थितिः एषा। अतः ते किं कुर्वन्ति इत्युक्ते फ्लाट् भवति, तदा केचन मार्गेण मित्राः गच्छन्ति, तत्र पादरक्षां स्थापयन्ति, अन्ये केचन तत्र स्थापयन्ति, एवं विभिन्नस्थानेषु ते स्थापयन्ति। विभिन्नसमयेषु ते प्रविशन्ति, आगच्छन्ति, उपविशन्ति। तदा रात्रि 10:00तः 12:00पर्यन्तं तेषाम् अन्तरङ्गे तदेव भारतात् बहिः यदा गच्छन्ति तदा एव भारतस्य महत्त्वम् अवगच्छन्ति। वयं तेषाम् अन्तरङ्गे भारतं प्रति कीदृशमनोभावः अस्ति इति वयं तदा अवगतवन्तः। तदा सम्भाषणवर्गः चलति स्म। इदानीं वर्षत्रयतः प्रतिवर्षं चित्रवारं दुबै मध्ये, अबुधाबि इत्यादि, कत्तर् इत्यादिषु अपि संस्कृतमन्थन् इति कार्यक्रमः चलति। तत्र भारतीयदूतावासस्य स्थाने 400 दुबै मध्ये दृष्टवान्, 400 जनाः आगच्छन्ति, न्यूनातिन्यूनम् एवम् उपविशन्ति, संस्कृते भाषणं प्रचलति, कार्यक्रमाः चलन्ति, विभिन्न अतिथयः आगच्छन्ति। एतादृशम् इदानीं प्रति चतुर्मासं तत्र प्रचलति। ते सर्वे संस्कृतम् अवगच्छन्ति, वदन्ति। एतावत् परिवर्तनम् आगतं। तत्र विद्यालयेषु संस्कृतं न आसीत्, इदानीं तत्र विद्यालयेषु संस्कृतपठनस्य आरम्भः अपि जायमानः अस्ति। एवम् आहत्य पश्यामः, पारम्परिकरीत्या अथवा औपचारिकरीत्या संस्कृतपठनं, शोधः इत्यादिकं चलति। तथैव संस्कृतभारत्याः विचारानुसारं सम्भाषणम्, एवमेव संस्कृतेन व्यवहारः भवेत् इति रीत्या अपि एवं कार्यं प्रचलति। आहत्य एतस्य परिणामः सम्पूर्णविश्वे 1 कोटि अधिकं जनाः संस्कृतेन सम्भाषणं कर्तुं समर्थाः सन्ति, वदन्तः अपि सन्ति। एतादृशाः संस्कृतमातृभाषी परम्परा केवलं भारते न, अमेरिकायामपि अस्ति, इंग्लैण्ड् मध्ये अपि अस्ति, गल्फ् देशेषु अपि सन्ति, बाली मध्ये एवं विदेशेषु बहुत्र मातृभाषा संस्कृतमस्ति इति वदन्तः, इति व्यवहरन्तः जनाः सन्ति इति आनन्दस्य विषयः। अनेन सह अस्माभिः चिन्तनीयः
विषयः एकः अपि अस्ति उक्त्वा विरमामि। यदा अत्र भागद्वयम् एकम् अहमेव उक्तवान्, तेषाम् अध्ययनं प्रचलति, प्राचीनतमा भाषा संस्कृतम् इत्यादिकं तेऽपि अङ्गीकुर्वन्ति। तत्र तेषाम् एकं मतम्, अस्तु प्राचीनतमा भाषा संस्कृतमस्ति, परन्तु एतस्य संस्कृतस्य मूलं भारतं नास्ति। कथनम् अवगतवन्तः? अमेरिकायां, जर्मनी मध्ये, इवन् बाली मध्ये अपि एतादृशः प्रचारः अस्ति। संस्कृतमेव प्राचीनतमा भाषा, परन्तु एतस्य मूलं भारतं नास्ति। पुनः कः देशः? उत्तरं तु नास्ति, परन्तु प्रचलति इति एकं। तत्र शोधकार्याणि चलन्ति। एकम् अस्माकं संस्कृतभारत्याः कार्यकर्ता एकः प्रबन्धविज्ञानी, सः चेन्नै मध्ये अस्ति। अस्माकं प्रिण्ट् पुस्तकं तस्य किं वदामः प्रकाशनं कार्यं कृतवान्। तस्य पुत्री सा चेन्नै मध्ये एव पठितवती, आचार्य MA उत्तम अङ्कं प्राप्य जयं प्राप्तवती। तस्य कृते अमेरिकातः आह्वानम् आगतम्, अत्र भवती PhD करोतु, पूर्णतया वयं स्पान्सर् कुर्मः, सम्पूर्णव्यवस्थां वयं कुर्मः। परन्तु किञ्चित् चिन्तनीयः, विषयं वयं दद्मः, तस्मिन् विषये करणीयः। विषयः कीदृशः इति तत्र ते केवलं एतादृशविषयाः, एकः विषयः वेदाः इत्युक्ते यद् वदति पुस्तकानि सन्ति, केवलं वनवासिनां किं वदामः धेनूनां पालनं कुर्वन्ति, तेषां जल्पनानि। शिवः इत्युक्ते तादृशानां मूर्खाणां नेता, एतादृशपुस्तकानि ते रचयन्ति। गणेशस्य विकृतं रूपं, तस्य विषये विभिन्नरीत्या प्रचारः। एवं भारतीयश्रद्धाकेन्द्राणि यानि सन्ति, संस्कृते विद्यमाना सम्पत्तिः या अस्ति, तत् सर्वं विकलं कृत्वा प्रकाशयन्ति, प्रचारयन्ति, तदर्थं सहयोगं यच्छन्ति। यदा इदानीं समीपकाले पोळक् विषये सर्वं वयं जानीमः, बैटल फॉर संस्कृत इत्यादि पुस्तकम् आगतम् इत्यादिकम् इदानीं जानीमः कथं तत्र विपरीतरीत्या भारतस्य विषये कार्यं प्रचलति, संस्कृतभाषां स्वीकृत्यापि प्रचलति इति। तथैव तादृशमेव विश्वसम्मेलनस्य सन्दर्भः अस्ति। तत्र तादृशकार्येषु अपि अस्माकं प्रयत्नः आरब्धः अस्ति, अस्माभिः गन्तव्यं, प्रवेष्टव्यं, वास्तविकता का इति दर्शनीयम्। एवमेव करणीयमिति अहं न वदामि, वस्तुस्थितिः का अस्ति तत् दर्शनीयं, तदर्थं संस्कृतं पठनीयं, तत्र यदस्ति तत् दर्शयामः, चिन्ता नास्ति। किन्तु तादृशकार्याणि अपि अस्माभिः करणीयानि सन्ति इति अस्माकं चिन्तने भवेत् इति केवलम् उक्त्वा, आहत्य विश्वे संस्कृतं प्रति एका आस्था अस्ति, आग्रहः अस्ति, इच्छाः सन्ति, आराधनारूपेण अपि पठन्तः सन्ति। यदा इङ्ग्लेण्ड् गतवान्, तत्र एकः कार्यक्रमः, एकः सभाकार्यक्रमः आसीत्। मम तु आङ्ग्लभाषणस्य तथा अभ्यासः नास्ति, किञ्चित् वक्तुं शक्यते। तदा अहं चिन्तितवान् कया भाषया वक्तव्यम् इति। तत्र प्रमुखाः आगताः आसन्, लण्डन् नगरे आसन्। ते उक्तं संस्कृतमेव वदतु, संस्कृतं श्रोतुं ते इच्छन्ति, संस्कृतश्रवणे अभिमानमस्ति। एतादृशी एका परम्परा अपि अस्ति। एतद्वयमपि अस्माभिः ज्ञातव्यं। तु आहत्य अस्माकं सर्वेषामपि पुरतः एकं निवेदनमेतदस्ति, अस्माकं परिचिताः, अस्माकं बान्धवाः यस्मिन् कस्मिन्नपि देशे ते संस्कृतं जानन्ति, अन्यदेशेषु उद्योगार्थं गच्छन्ति, गतवन्तः, अस्माकं परिचिताः सन्ति इत्यादिकम् अस्ति। कृपया तेषां विवरणं ईमेल्, दूरवाणीसङ्ख्या इत्यादिकं यच्छतु हिमांशु महोदयस्य कृते वा अथवा गुरुजी कृते वा जितेन्द्रजी कृते वा कस्यापि कृते यच्छतु। येन संस्कृतभारती कार्ये येन दृष्ट्या अस्माभिः संस्कृतं द्रष्टव्यं, संस्कृतं पठनीयं, केवलं संस्कृतं न
तत्र एका दृष्टिः अपि आवश्यकी, अन्यथा तत् सफलं न भवति। तया रीत्या सर्वेषु देशेषु अपि संस्कृतभारत्याः नेतृत्वे इत्युक्ते सर्वत्र संस्कृतभारती नाम्ना कारणीयमिति नास्ति, अतः संस्कृतभारत्याः दृष्टिः आवश्यकी। तया रीत्या संस्कृतकार्यं वर्धयितुं शक्नुमः। तत्र सर्वेषां व्यापकत्वेन उदाहरणपुरस्सरं मार्गदर्शनं कृतवन्तः आचार्येभ्यो पुरुषो धन्यवादाः प्रकल्प्यन्ते। वेदान्तोपनिषदां शूरां संस्कृतैकमतीं सदा अक्षयानन्दपादान्तान् वन्दे श्री स्वामिनः मुहुः। सत्राध्यक्षरूपेण विराजमानाः परम पूज्याः अक्षयानन्दस्वामिनो महाभागाः सादरं प्रार्थ्यन्ते यत् स्वीयाध्यक्षीयप्रवचनेन अस्मान् प्रेरयेत्। मित्रेण नन्दकुमारेण चर्वणं पुनरुक्तिदोषाय च भवति। अतः तद्विषये बहु समीचीनं तावत् वदामि, परं केचन अंशाः अस्माकं कृते चिन्तनीयाः निश्चयेन सन्ति। यथा आदरणीयेन नन्दकुमारेण उक्तम्, अस्माकं शास्त्रेषु कानिचन वर्णनानि लभ्यन्ते। विमानविषये वा यस्मिन् कस्मिन् वा विषये वयं कल्पनाः सन्ति इति चिन्तयामः। तद्विषये वक्तुकामोऽस्मि। कल्पना वा स्वप्नं वा जगति विद्यमानस्यैव सम्भवति। अविद्यमानस्य कल्पना अपि न सम्भवति, स्वप्नः अपि न सम्भवति। अतः शास्त्रेषु वर्ण्यते स्वप्नावस्थायाः विषये इति चिन्तयामश्चेत् कल्पनायाः विषये द्वयमपि समानं भवति। जागृतावस्थायां यद् दृष्टं यद् श्रुतं तज्जनितवासनया स्वप्नः भवति। जागृतव्यवहारे अस्माभिः यत्किमपि दृष्टमस्ति यत्किमपि श्रुतमस्ति तद्विहाय विश्वे न केनापि स्वप्नः द्रष्टः न च शक्यते, तमपि कल्पयितुं न शक्यते। अतः शास्त्रेषु यदि किमपि अस्ति तस्मिन् विश्वासः अस्माकं कर्तव्यः। एकं। द्वितीयः अंशः अस्ति, ज्ञानं विना किमपि कर्तुं न शक्यते। इवन् ब्रह्मा अपि जगतः सृष्टिं कर्तुं न शक्नोति। अतः वेदेषु उपनिषत्सु सर्वत्र उल्लेखः लभ्यते, स तपो तप्यत, तपस्तप्त्वा अथवा तपसा क्रियते ब्रह्म। मुण्डके अस्ति। तपः इत्युक्ते किम्? आलोचने इत्युक्ते ज्ञानं। तपसा नाम ज्ञानेन यत्किमपि कर्तुम् अस्ति तस्य विधिज्ञतया यत् ज्ञानमस्ति तन्नाम तपः। अतः ज्ञानं समीपदेशेभ्यः बहवः आगच्छन्ति। ते कदाचित् वर्षं कदाचित् काञ्चन मासान् वा तत्र तिष्ठन्ति। तत्र यः स्वामी वर्तते सः एव मां प्रार्थितवान्, एते सर्वे संस्कृतं पठितुम् इच्छन्ति, भवान् किञ्चित् सहायं करोतु। यतः आरम्भे 3 वर्षाणि तु मम पूर्णतः अज्ञातवासः आसीत्, केऽपि न ज्ञातवन्तः कोऽहम् इति। मां विहाय अहं सङ्घकार्यकर्ता वा संस्कृतभारत्याः
संस्कृतं जानामि वा पाठयामि स्म वा किमपि ज्ञानं कस्यापि नासीत्, कल्पनापि नासीत्। परन्तु अनन्तरं कुतश्चित् अन्विष्य केचन प्राप्तवन्तः। तदनन्तरम् अहं पुनः जगप्रसिद्धः अभवं। किं करणीयम्, अन्यगतिः नास्ति। अतः ते आगत्य श्रुत्वा आगत्य मां प्रार्थितवन्तः, कृपया भवान् पाठयतु। अस्तु इति अङ्गीकृतं। ते सर्वेपि आङ्ग्लमपि न जानन्ति, अहमपि आङ्ग्लं सम्यक् न जानामि, किञ्चित् जानामि। यतः पूर्वं बाल्यकाले यत् पठितमासीत् तस्य उपयोगः जीवने न अभवत्। केवलं सम्भाषणम् अथवा संस्कृतविषये शिक्षणं तादृशानि एव कार्याणि आसन्। आङ्ग्लं वक्तुं तु अवसरः न प्राप्तः। समस्या का इत्युक्ते एकं ते अपि आङ्ग्लं न जानन्ति, अहमपि न जानामि सम्यक्तया। तथापि तेषां संस्कृतं पठितुम् इच्छा पठन्ति, श्रद्धया पठन्ति। महिलाः सन्ति काश्चन, अनन्तरं पुरुषाः अपि सन्ति। तत्र वयः अपि चिन्तयामः चेत् महिलासु याः सन्ति 80 वर्षीया अपि एका माता अस्ति। तथा श्रद्धया संस्कृतं पठति, एकमेकम् अक्षरं नावगच्छति चेत् पुनः पुस्तकानि स्वीकृत्य, हिन्दी पुस्तकानि स्वीकृत्य हिन्दी पठति। तेषां पुरतः उपविश्य अक्षरपठनं, तस्य कथम् उच्चारणं करणीयं, मम पुरतः अपि समयं निष्कास्य अध्ययनं कुर्वन्ति। अहं यदा द्वितीयदिने पाठयितुं गच्छामि तदा सर्वानपि अनुशान्तिं वदन्ति। अर्थः कः? पठितुं तेषां यथा उत्साहः अस्ति तथा पाठयितुम् अस्माकं सामर्थ्यम् आवश्यकम्। उत्साहः तु अस्ति, वयं सम्भाषणशिबिरं पाठयितुं चिन्तयामः, इच्छामः। परन्तु सम्भाषणशिबिरमपि सम्यक् पाठयितुम् उत्तमरीत्या कला प्राप्तव्या इति एतस्मात् पूर्वसत्रे चिन्मयेन यथा उक्तं, सः गभीरः विषयः अस्ति, चिन्तनीयं तद्विषये। एवं सन्ति ते वैदेशिकाः। अपरम् एकम् उदाहरणं, बहवः जनाः योगं पठितुं, तन्नाम ते तत्तत् देशे योगविषये, वेदान्तविषये, गीताविषये सर्वं शृण्वन्ति जनेभ्यः, जनमुखात्। जनश्रुतिरेषा तेषां श्रोतुम्। अनन्तरं ते प्रभाविताः भवन्ति। उद्योगं सर्वं त्यक्त्वा अथवा विरामं स्वीकृत्य वर्षं यावत् कथञ्चित् ते पारमागतुम्, इत्युक्ते पार आदेशं, किं वदामः, वीसा निमित्तं संस्कृतभाषायां भवन्तः इदानीम् अधिकं चिन्तयेयुः। वीसा, कथञ्चित् वीसा प्राप्यते, भारतम् आगच्छन्ति। अनन्तरं तेषां कल्पनायां किं भवति, कश्चन साधुः भवेत् अथवा कश्चन विद्वान् अस्ति, तिलकं सम्यक् कृतवान् अस्ति, अनन्तरं धौतवस्त्रम् इत्यादिकम् इत्यादिकं ते तथा अन्वेषणं कुर्वन्ति, गच्छन्ति पठितुं। परन्तु तथा कोऽपि सम्यक् पाठयिता न लभ्यते यथा ते इच्छन्ति। ते किम् इच्छन्ति, आरम्भतः संस्कृतेन अहं पठामि, संस्कृतेन पाठयितुं विद्वांसः अपि सिद्धाः न भवन्ति सहजतया। कारणद्वयं भवति, विदुषां भाषा तथा अस्ति, यथा शीघ्रतया यदि अवगन्तुं न शक्यते, कार्यकर्तॄणां सम्पर्कं प्राप्य वा कथञ्चित् अपि। तथा एकम् उदाहरणं ददामि चेत् पर्याप्तं। स्वीडन् देशीया एका अनुवैद्या अस्ति, नर्स्, तत्र कार्यं करोति। वर्षद्वयं धनार्जनं कृत्वा तृतीयवर्षे अवकाशं स्वीकृत्य 6 मासानां कृते वीसा प्राप्य आगच्छति भारतम्। आगत्य सा त्रिवारं तु एवमेव आगत्य अन्वेषणं कृत्वा अटित्वा गतवती, कदाचित् नेपालं, वाराणसीं, कुत्रचिदपि। अनन्तरम् अस्माकं सम्पर्कं प्राप्य मया सह अपि 3 मासान् स्थितवती। उत्तमं संस्कृतं पठितवती। संवादशालां गत्वा केवलं 15 दिनानि न, मासत्रयं स्थितवती। आरम्भे पठितवती, तदनन्तरं साहाय्यं कृतवती, सर्वैः सह मिलित्वा सम्भाषणम्। उत्तमं संस्कृतं भाषते सा, बहु सम्यक्तया। सुषमा स्वराज् अपि दृष्टवती तावत्, तया सह एकम् इण्टर्व्यू अपि आसीत्, केचन स्वीकृतवन्तः। तदपि उदाहरणमस्ति। अर्थात् जनाः अत्र पठितुम् आगच्छन्ति। यदि उत्तमः जनः नास्ति, अस्माकं सन्यासिनाम् अनुभवः अस्ति,
पठनीयः इति योगं पठितुम् आगच्छन्ति आश्रमम् गच्छन्ति आश्रमान्तरं गत्वा अपि योग्यः शिक्षकः न लभ्यते अतः धनं समाप्तं भवति कालः समाप्तः प्रतिगन्तुं न शक्यते अनन्तरम् एकस्मात् आश्रमात् अन्य आश्रमं प्रति एकस्मात् हस्तात् अन्य हस्तं प्रति एवमेव केवलं जीवनं गच्छति समाप्तं भवति कदाचित् वयं पश्यामः श्मश्रुः वर्धितः अस्ति भोजनं नास्ति किं करणीयमिति योगं पठितुम् आगताः वेदान्तं पठितुम् आगताः जीवनं नाशितवन्तः एवम् अस्ति तेषां वयं पठितुं कदाचित् न इच्छामः अन्यविषयं तेषाम् अस्ति वयं तद्विषये किं कर्तुं शक्नुमः बहुविधं कर्तुं शक्नुमः अतः तदूर्ध्वस्तरस्य शिक्षणस्य अपि अस्माभिः चिन्तनं करणीयं शास्त्रं पठनीयं पाठयितुमपि कला पठनीया तत्सर्वमपि आवश्यकमस्ति महती आवश्यकता अस्ति इति चिन्तयित्वा किञ्चित् उक्तवान् बहु वक्तुं किमपि नास्ति बहु सम्यक्तया उक्तवान् अस्ति इन्दुमार्जी बहु धन्यवादः अस्माकं सर्वेषां स्पष्टीकरणाय अध्यक्षत्वेन धन्यवादान् समर्पयामि वयं धन्यवादाः प्रदर्शयन्ति कालोऽयमस्ति धन्यवादज्ञापने सत्राध्यक्षरूपेण मञ्चम् अलङ्कुर्वद्भ्यः परं पूज्य अक्षयानन्द सरस्वती स्वामी महाभागेभ्यः संस्कृतभारती पूज्यप्रान्तपक्षतः कार्तज्ञं प्रकटयामि सत्रेऽस्मिन् मुख्यवक्तृत्वेन अस्माकं मार्गदर्शनं कृतवन्तः श्री नन्दकुमार महोदयेभ्योऽपि धन्यवादान् प्रकटयामि सत्रेऽस्मिन् समागतान् समेषामपि एकतन्त्रेण धन्यवादान् प्रकटयामि वयं सर्वे फेस्बुक् इति तन्त्रम् उद्घाटयामः तत्र सर्च मध्ये संस्कृत SAMSKRIT संस्कृत स्पेस BHARTI इति विलिख्य सर्च कुर्वन्ति तदानीं पश्यन्तु पुनः वदामि SAMSKRIT संस्कृत NMM इति लिखन्तु भारती BHARTI तदानीं सम् इति विलिख्य चिह्नम् आगच्छति लोगो तत्र ब्लू टिक इत्यपि अस्ति नीलवर्णेन चिह्नितम् अस्ति तत् उद्घाटयन्तु केवलं सं लिखितम् आगच्छति संस्कृता अधिवेशनं साक्षात् गणे अहं प्रेषितवान् अस्मि सर्वे प्राप्तवन्तः सर्वेपि लैक् कुर्वन्तु इदानीं ट्विटर विषये पश्यामः लाइक करिए हाँ लैक् करिए इदानीं ट्विटर विषये ट्विटर मध्ये अस्माकं ट्विटर हैंडल अस्ति @SB small SB underscore भारतीय BHARATIYA